दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे कुत्रमसे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। ॐ यमं देवा सपत्नीकं सुभगं महते क्षेत्राय महते देशाय महते दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे कुत्रमसे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। ॐ यमं देवा सपत्नीकं सुभगं महते क्षेत्राय महते देशाय महते दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे कुत्रमसे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। ॐ यमं देवा सपत्नीकं सुभगं महते क्षेत्राय महते देशाय महते दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे कुत्रमसे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। ॐ सपत्नीकं सुभगं महते क्षेत्राय महते देशाय महते दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। ॐ यमं देवा सपत्नीकं सुभगं महते क्षेत्राय महते देशाय महते दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे कुत्रमसे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। ॐ यमं देवा सपत्नीकं सुभगं महते क्षेत्राय महते देशाय महते दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे कुत्रमसे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। ॐ यमं देवा सपत्नीकं सुभगं महते क्षेत्राय महते देशाय महते दानराजायन्द्रसंज्ञाय यममुखे कुत्रमुखे कुत्रमसे विषये करोमि राजा सोमोऽस्माकं ब्राह्मणानागुं राजा स्वाहा। इदं सोमाय इदं नमः। ॐ अग्निर्जयति रूपाक्षी गायत्री छन्द गायत्री छन्द भौम देवता भौमप्रीतये भौमप्रीतये अष्टोत्तरशतसङ्ख्या खदिरसमिद्भूमिः विनियोगः। ॐ अग्निमूर्धादिवः पृथिव्यायम् अपागुं रेतागुं चितवते स्वाहा। ॐ अग्निमूर्धादिवः कपते पृथिव्यायम् अपागुं रेतागुं चितवते स्वाहा। कपते पृथिव्यायम् अपागुं रेतागुं चितवते स्वाहा।